ॐ श्री गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडवाध्यायं क्षेत्रक्षेत्रज्ञविभागयोगं पतिहेनव श्लोकम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च ఇంద్రియ వస్తు విషయములు అన్నింటినీ ఆయన గ్రహించగలిగిన ఆయన ఇంద్రియ రహితుడు ఆయనకు దేని పట్ల కూడా మమకారానుబంధము లేదు అయినా ఆయనే అన్నింటినీ సంరక్షించి పోషించేవాడు ఆయన నిర్గుణుడు అయిన ప్రకృతి త్రిగుణములకు భోక్త ఆయనే సర్వేంద్రియ సర్వేంద్రియ గుణాభాసం सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् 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 सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तम् असक्तं सर्वभृच्च सर्वभृच्छ असक्तम् सर्वभृच्चैव असक्तम् सर्वभृच्छ निर्गुणं निर्गुणं गुणभोक्तृ गुणभोक्तृ च निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च <lectriczzo> सर्वेन्द्रियगुणाभासं सर्वेन्द्रियगुणाभासम् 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 सर्वेन्द्रियविवर्जितम् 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 सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तम् असक्तम् सर्वभृच्छ सर्वभृच्छ असक्तम् सर्वभृच्छ असक्तम् सर्वभृच्छ निर्गुणं निर्गुणं गुणभोक्तृ गुणभोक्तृ च च निर्गुणं गुणभोक्तृ च निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृचैव असक्तम् सर्वभृच्चैव निर्गुणं गुणभोक्तृ च निर्गुणं च सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियविवर्जितम् असक्तम् असक् सर्वभृत्यैव निर्गुणं गुणभोक्तृ च निर्गुणम् गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृत्यैव निर्गुणम् गुणभोक्तृ च असक्तम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्च निर्गुणम् गुणभोक्तृ असक्तभृम् गुणभोक्तृ सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् सर्वभृच्च निर्गुणम् गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्छैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्छैव निर्गुणम् गुणभोक्तृ च सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्चैव निर्गुणम् गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृचैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृचैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृचैव निर्गुणं गुणभोक्तृ च असक्तं सर्वभृचैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृचैव निर्गुणं गुणभोक्तृ च सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तम् सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्छैव निर्गुणं गुणभोक्तृ च

सर्वेन्द्रियगुणाभासम् सर्वेन्द्रियविवर्जितम् असक्तम् सर्वभृच्छैव निर्गुणम् गुणभोक्तृ च सर्वम् श्रीकृष्णर्पणमस्तु